उच्छिष्टगणपतिस्तोत्रम्। देव्य उवाच। नमामि देवं सकलार्धदं तं सुवर्णवर्णं भुजगोपवीतं गजाननं भास्करमेकदन्तं लम्बोदरं वारिभवासनं च केयूरिणीं हरिकिरीटजुष्टं चतुर्भुजं पाशवराभयानि शृणिञ्च हस्तं गणपं त्रिनेत्रं सचामरश्रीयुगलेन युक्तं षडाक्षरात्मनल्पभूषं मुनीश्वरै भार्गवपूर्वकैश्च संसेवितं देवमनाथकल्पं रूपं मनोज्ञं शरणं प्रपद्ये वेदान्तवेद्यं जगतामधीशं देवादिवन्द्यं सुकृतैकगम्यं स्तम्भे रमास्यं ननु चन्द्रचूडं विनायकं तं शरणं प्रपद्ये भवाख्यदावानलदह्यमानं भक्तं स्वकीयं परिषञ्चते यः गण्डसूत्राम्भोभिरनन्यतुल्यं वन्दे गणेशं च तमोरिनेत्रम् शिवस्य मौलावलोक्य चन्द्रं सुषुण्डाय मुग्धतया स्वक्रियम् भग्नं विषाण्णं परिभाव्य चित्ते आकृष्टचन्दो गणपोऽवतान्नः पितुर्जटाजूटतटे सदैव भागीरथी तत्र कुतूहलेन विहर्तुकामः सा महीद्रपुत्रया निवारितः पातु सदा गजास्यः लम्बोदरो देवकुमारसङ्गैः क्रीडन् कुमारं जितवान् निजेन करेण चोत्तोल्यननर्तरम्यं दन्तावालस्योभयतः सपायात् आगच्छ होच्चै हरिणाभिपद्मं ददर्श तत्रासु करेण तच्छ उदर्तुमिच्छान् विधिवादवाक्यं मुमोच भूत्वा चतुरो गणेशः निरन्तरं संस्कृतदानपट्टे लग्नां तु गुञ्जद्भ्रमरावलीं वै तं श्रोत्रातलरैपसारयन्तं स्मरेद्गजास्यं निजहृत्सरोजे विश्वेशमौलिस्थितजह्नुकन्या जलं गृहीत्वा निजपुष्करेण हरं सलीलं पितरं स्वकीयं प्रपूजयन् हस्तिमुखः सपायात् स्तम्भे रमास्यं गुरुशृणाङ्गरागं सिन्धूरपूरऋणकान्तकुम्भं कुचन्दनासृष्टकरं गणेशं ध्याये स्वचित्ते सकलेष्टदन्तं सभीष्ममातर्निजपुष्करेण जलं समादाय कुचौ सुमातुः प्रक्षालयामास षडासपीतौ स्वार्धं मुदेशौ कलभाननोऽस्तु सिञ्चामनागं शिशुभावमाप्तं केनापि सत्कारणो धरित्र्यां वक्तारमाज्यं नियमादिकानां लोकैकवन्द्यं प्रणमामि विघ्नम् आलिङ्गितं चारुरुचा मृगाक्ष सम्भोगलोलं मदविह्वलाङ्गं विघ्नौघविध्वंसनसक्तमेकं नमामि कान्तं दुरदाननं तं हेरम्ब उद्यत् रविकोटिकान्तः पञ्चाननेनापि विचुम्बितास्यः मुनीन् सुरारान् भक्तजनान् च सर्वान् सपातुरध्यासु सदा गजास्यः द्वैपायनोक्तानि सनिश्चयेन स्वदन्तकोट्या निखिलं लिखित्वा दन्तं पुराणां शुभमुन्दमौलिस्त्वभोभिरुग्रं मनसा स्मरामि क्रीडातटान्ते जलदा विभास्ये वेलाजले लम्बपतिः प्रभीतः विचिन्त्य कस्येति सुरास्तदातं विश्वेश्वरं वाग्भिरभिष्टुवन्ति वाचां निमित्तं सनिमित्तमाद्यं पदं त्रिलोक्यामदतत् स्तुतीनां सर्वैच्छवन्द्यं न च तस्य वन्द्यः स्थाणोः परं रूपमसौ सपायात् इमं स्तुतिं यः पठतीह भक्त्या
समाहितप्रीतिरतीव शुद्धः संसेव्यते चेन्दिरया नितान्तं दारिद्र्यसङ्गं सविदारयन्नः इति श्रीरुद्रायमलतन्त्रे हरिहरगौरीसंवादे उच्छिष्टगणेशस्तोत्रं समाप्तम्।